धृतश्रवो देवस्य सानसि सत्यं चित्रश्रवस्तमम् मित्रो जनान जातगतिप्रजानन् मित्रोदाधारपृथिवीमुतद्याम् मित्रः कृष्टीरनिविषाभिचष्टे सत्याय हव्यन्मृतपद्विधेम प्रसमित्रभर्तो अस्तु प्रगस्वानगस्त आदित्यशिक्षति व्रतेन न हन्यते न जीयते त्वोतो नैनवगुंहो अश्चोत्यन्तितो न दूरात् ॐ आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्यजेन सविता रथेना देवो याति भुवना विपश्यन् उद्वयं तमसस्परिपश्यन्तो ज्योतिरुत्तरम् देवं देवत्रा सूर्यमगं ज्योतिरुत्तमम् उदुत्तिं जातवेदसं देवं वहन्ति केतवः दृशे विश्वागसूर्यं चित्रं देवानामुदगातनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगो सूर्य आत्मा जगतस्तस्थुषश्च तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत् पश्येम शरदश्शतं जीवेम शरदश्शतं नन्दाम शरदश्शतं मोदाम शरदश्शतं भवाम शरदश्शतमो शृणवाम शरदश्शतं शरदश्शतमजीतास्याम शरदश्शतं ज्योक्च सूर्यं दृशे य उदगान् महतोर्नवात् विभ्राजमानः शरीरस्य मध्य उमावृषभो नोहिताक्षः सूर्यो विपश्यन्मनसा आसत्येन रकसा वर्तमानो निवेशकं नमृतं मर्त्यं च हिरण्यजेन सविता रथेना देवो याति भुवना विपश्यन् उद्भगं तपसस्परिपश्यन्तो ज्योतिरुत्तरं देवं देवत्रा सूर्यमगन्मज्योतिरुत्तमम् उदुद्यं जातवेदसं देवं वहन्ति केतवः ऋषे विश्वागसूर्यं चित्रं देवानामुदगातनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा तस्थुषं च तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत् पश्येम शरदश्शतं जीवेम शरदश्शतं नन्दाम मोदाम शरदश्शतं भवाम शरदश्शतमो शृणवाम शरदश्शतं प्रप्रभाम शरदश्शतमजीतास्याम शरदश्शतं ज्योक्च सूर्यं दृशे य उदगान् महतोर्नवात् विभ्राजमानः शरीरस्य मध्यात् वृषभो लोहिताक्षः सूर्यो विपश्चिन्मनः